నిలబడండి, తర్వాత నిలబడే అవకాశం దొరకదు. శ్రీనాగనిత్య సీతాలక్ష్మీ నామధేయం విశాఖానక్షత్రే వృశ్చికరాశుజాతిం యజమానస్య మాతుః భ్రమరాంబానామధేయం గోత్రోద్భవస్య సత్యవస్య శ్రీమాన్ శ్రీమతః శ్రీమాన్ శ్రీమతః హరిత. ज्येष्ठानक्षत्रे वृश्चिकराशुजातिं नन्दीश्वरनामधेयस्य आर्द्रानक्षत्रे मिथुनराशुजातस्य शतस्य उत्तरानक्षत्रे कन्याराशुजातस्य यजमानस्य शनकुलगोत्रोद्भवस्य यादगिरीनामधेयस्य मकरराशुजातस्य नागलक्ष्मीनामधेयं ज्येष्ठानक्षत्रे वृश्चिकराशुजातिमां श्रीमतः मिर्यकुलगोत्रोद्भवस्य माधवरपु श्रीरङ्गारावु नामधेयस्य धनिष्ठानक्षत्रे मकरराशुजातस्य शरीरे शुक्लादि सप्तधातुभ्यः दोषत्रयनिमित्त सर्वरोगनिवारणपूर्वक शरीरदृढत्वसिद्धिद्वारा प्राणभिक्षां दत्वेन सम्भावित सकल दुर्दोष पीडपरिहारार्थम् अरुणानामधेयं पुब्बानक्षत्रे सिंहराशुजातिं वंशी कृष्णानामधेयस्य अश्विनी नक्षत्रे मेषराशुजातस्य धर्मपत्नीः लक्ष्मी मानसानामधेयं पुनर्वसु नक्षत्रे मिथुनराशुजातिं अमर्त्यानामधेयस्य भ्रातुः कोण्डलरावु नामधेयस्य विशाखानामल्लि प्रियांका नामधेयं उत्तरानक्षत्रे कन्याराशुजातिं शीघ्रमेव पाणिग्रहण अधिकार योग्यता सिद्धिद्वारा पशुपनेति गोत्रोद्भवस्य वैष्णवी देवी नामधेयं श्रवणानक्षत्रे मकरराशुजातिं सकल विद्यापारंगता सिद्धिद्वारा शरीरे शैलजानामधेयं वंशीचारी नामधेयस्य हस्तानक्षत्रे कन्याराशुजातस्य कौण्डिन्यगोत्रोद्भवस्य साईनाथ गौड नामधेयस्य नभ्यश्रीनामधेयं यजमानस्य श्रीवल्लीनामधेयस्य विघ्नेश गौड नामधेयस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य गोल्लनपल्लि मुरली वेंकट शेष महेश नामधेयस्य मघानक्षत्रे सिंहराशुजातस्य यजमानस्य शरीरे शुक्लादि सप्त धातुभ्यः दोषत्रय जनित सर्वरोग निवारणपूर्वक शरीर दृढत्व सिद्धिद्वारा प्राणभिक्षां दत्वेन सम्भावित सकल दुर्दोषपीड परिहारार्थं जयश्रावणी नामधेयं श्रवणानक्षत्रे मकरराशुजातिं भानुतेजश्री शिवांशु नामधेयस्य उत्तराषाढानक्षत्रे धनुर्राशुजातस्य कौण्डिन्यमहामुनि गोत्रोद्भवस्य मनोज कुमार गौड नामधेयस्य हस्तानक्षत्रे कन्याराशुजातस्य व्यापारयो दिनदिनाभिवृद्धिसिद्ध्यर्थं लता नामधेयस्य श्रेयांस नामधेयस्य तन्मीक्षा नामधेयं शिवगोत्रोद्भवस्य वेणुगोपाल नामधेयस्य मृगशिरानक्षत्रे वृषभराशुजातस्य नष्टद्रव्य सम्प्राप्तिद्वारा व्यापारयो दिनदिनाभिवृद्धि सिद्धिद्वारा शीघ्रमेव पाणिग्रहणाधिकारणशीलाकाशनामधेयस्य भरणी नक्षत्रे मेषराशुजातस्य रानी नामधेयस्य आर्द्रा नक्षत्रे मिथुनराशुजातस्य यजमानस्य ऋषिकेश नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशुजातस्य।